इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः निक्षितः शास्त्री। आदौ मुख्य वार्ताः। भारतीय वायुसेनायाः हेलीकॉप्टर यानम् MI-17V5 इति अद्य तमिलनाडोः नीलगिरी जनपदस्य कुन्नूरस्य अरण्ये दुर्घटनाग्रस्तं जातम्। अस्मिन् याने रक्षाप्रमुखः विपिनरावतः तथा च त्रयोदश अन्ये आसन्। रक्षामन्त्री च प्रधानमन्त्रिणम् अस्याः दुर्घटनायाः विषये संसूचितवान्। श्वः संसदं सूचयिष्यति। वायुक्षेत्रे प्रक्षेपार्थं निर्मितस्य ब्रह्मोस प्रक्षेपास्त्रस्य संस्करणम् ओडिसायाः चान्दीपुरतः साफल्येन प्रक्षेपितं विस्फोटितं च। भारतीय रिजर्व बैंक इत्यनेन स्वकीयायां कुसीद प्रतिशततायां किमपि परिवर्तनं न कृतमस्ति। राष्ट्रपतिः रामनाथ कोविन्दः मुम्बय्यां जलसेनायाः 22 मिसाइल वेसल स्क्वाड्रन इति सैनिकांशं राष्ट्रपतेः स्तरानुगुणकं सम्मानपताकां च दत्तवान्। अपि च राष्ट्रव्यापि सूच्यौषध वितरण अभियानान्तर्गतं 45,00,029,00,000 उत्तर एकाब्ज संख्याकानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। सहैव स्वस्थतामितिश्च 98.36% संजाता अस्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। अथ वार्ताः विस्तरेण। भारतीय वायुसेनायाः लघु वायुयानं हेलीकॉप्टर MI-17V5 इति अद्य तमिलनाडोः नीलगिरी जनपदस्य कुन्नूरस्य अरण्ये दुर्घटनाग्रस्तं जातम्। अस्मिन् याने रक्षाप्रमुखः बिपिन रावतः तथा च 13 अन्ये विद्यमानाः आसन्। रक्षाप्रमुखेन समं तस्य भार्या अपि अस्मिन् हेलीकॉप्टर मध्ये आसीत्। एतत् हेलीकॉप्टर यानं सुलूर वायुसैन्यस्थलं प्रति मार्गे आसीत्। 11 शरीराणि यानि अधुना यावत् प्राप्तानि, तेषां परिचय विषये आधिकारिक सूचना नास्ति। रक्षामन्त्री राजनाथ सिंह अस्याः दुर्घटनायाः सन्दर्भे संसदं श्वः ज्ञापयिष्यति। दुर्घटनायाः कारणानां परिज्ञानाय त्वरितान्वेषणाय आदेशाः प्रदत्ताः सन्ति। रक्षामन्त्रिणा राजनाथ सिंहेन वायुसैन्य प्रमुखः एयर चीफ मार्शल विवेकराम चौधरी घटनास्थलं प्राप्तुं कथितोऽस्ति। रक्षामन्त्री राजनाथ सिंहः प्रधानमन्त्रिणम् अस्याः दुर्घटनायाः विषये संसूचितवान्। श्रीमान् सिंहः रक्षाप्रमुखस्य गृहम् अपि गतवान्। वायुक्षेत्रे प्रक्षेपार्थं निर्मितस्य ब्रह्मोस प्रक्षेपास्त्रस्य संस्करणम् ओडिसायाः चान्दीपुरतः साफल्येन प्रक्षेपितं विस्फोटितं च। अस्य प्रक्षेपणं Sukhoi-30MK इत्यनेन प्रथमेन कृतम्। अस्य इतः पूर्वं जुलाई मासे परीक्षणं कृतमासीत्। अवसरेऽस्मिन् रक्षामन्त्री राजनाथ सिंहः रक्षानुसन्धान विकास परिषदं भारतीय वायुसेनाम् उद्योगं च सफल परीक्षणाय विस्फोटनाय च प्रशंसापूर्वकं वर्धापितवान्। भारतीय रिजर्व बैंक इत्यनेन स्वकीयायां कुसीद प्रतिशततायां किमपि परिवर्तनं न कृतमस्ति। मौद्रिक नीति समित्या तन्यभावं रक्षित्वा एषः निर्णयः सर्वसम्मत्या स्वीकृतः। द्वैमासिक मौद्रिक नीति समीक्षायाः घोषणां कुर्वन् रिजर्व बैंक प्रमुखः शक्तिकान्तदासः उक्तवान् यत् सीमान्तस्थायि सौविध्यस्य प्रतिशतता तथा च प्रमुख कुसीद प्रतिशतता च रेपो रेट इति 2.5.4% तथा च रिवर्स रेपो रेट इति 3.5.3% स्थास्यतः। अर्थव्यवस्थायां वृद्धौ सन्तुष्टिं प्रकटयन् श्रीमान् दासः उक्तवान् यत् अगस्त मासात् सर्वकारीय व्ययोऽपि वर्धितः। रिजर्व बैंकेन वर्तमान वित्तीय वर्षे सकल गार्हिकोत्पाद वृद्धि प्रतिशतता 5.9% भविष्यति इति अनुमीयते।
संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः रामनाथ कोविन्दः मुम्बय्यां जलसेनायाः 22 मिसाई वेसल स्क्वाड्रन इति सैनिकांशं राष्ट्रपतेः स्तरानुगुणकं सम्मानपताकं दत्तवान्। चिह्नाधिकारी लेफ्टिनेंट युद्धी सुहा राष्ट्रपतेः सम्मानपताकां स्वीकृतवान्। एतत् सम्मानं सर्वोच्चतमम् अस्ति यद्धि सर्वसेनाध्यक्षात् सैनिकांश भागाय दीयते। राष्ट्रपतिः सैनिकान् अधिकारिणश्च सम्बोधयन् वर्धापयन् च उक्तवान् यत् सम्मानप्रदानस्य अवसरोऽयं महत्वपूर्णः अस्ति यतोहि देशः स्वर्णिम विजयवर्षं परिपालयन्नस्ति। वायुसेनाप्रमुखः एयर चीफ मार्शल विवेक रामचौधरी अद्य प्रोक्तवान् यत् भारतं युद्धनीतेः परिवर्तनकाले वर्तते। वयं नवीनाम् आक्रामक युद्धनीतिं समाप्नुमः। देहल्याम् एकस्मिन् कार्यक्रमे भाषमाणः वायुसैन्यप्रमुखः सबलं प्रोक्तवान् यत् आधुनिके काले अस्माभिः अस्माकं प्राथमिकताः पुनः सन्दिशेयाः। साम्प्रतं यावत् राष्ट्रव्यापि सूच्यौषध वितरण अभियानन्तर्गतं 45 लक्षाधिक 29 कोटि उत्तर एकाब्ज संख्याकानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। देशे सक्रिय प्रकरणानां संख्या 94,000 प्रायः अस्ति यद्धि विगतेषु 55-55 दिवसेषु सर्वातिन्यूना अस्ति। सहैव हि स्वस्थतामितिश्च 98.36% संजाता अस्ति। स्वास्थ्यमन्त्रालयः उक्तवान् यत् विगत 24 होरासु 10,000 जनाः स्वस्थीभूताः सन्ति। अस्मिन्नेव कालांशे 8,439 जनाः नूतनत्वेन संक्रमिताः सन्ति। केन्द्रीय मन्त्रिमण्डलेन प्रधानमन्त्री आवास योजना ग्रामीण इत्यस्याः योजनायाः 24-2000 ख्रीष्टाब्दं यावत् विस्ताराय स्वीकृतिः प्रदत्ता। वार्ताहरान् सम्बोधयन् नवदेहल्यां सूचना प्रौद्योगिकी मन्त्री अनुराग ठाकुरः प्रोक्तवान् यत् अनया योजनया ग्रामीण क्षेत्रेषु सर्वेभ्यः गृहम् इति लक्ष्यस्य पूर्तिः भविष्यति। सः अकथयत् एषा योजना 55-1,00,000 अवशिष्टगृहाणां निर्माणं करिष्यति। प्रधानमन्त्री नरेन्द्रमोदी गुरोः तेग बहादुर वर्यस्य बलिदान दिवसे सश्रद्धं श्रद्धाञ्जलिं समर्पितवान्। सः एकेन ट्वीट सन्देश माध्यमेन उक्तवान् यत् पूज्यः तेग बहादुर वर्यः अस्मद् इतिहासे अविस्मरणीयं स्थानं धत्ते। सः उक्तवान् यत् श्री तेग बहादुर वर्यः अन्तिमश्वासं यावत् अत्याचारं विरुध्य युद्धं कृतवान्। केन्द्रशासिते जम्मू कश्मीरे एकः आतंकवादी सुरक्षाबलैः सह संघर्षे शोपिया जनपदस्य चोलान क्षेत्रे अद्य प्रातः व्यापादितः। अन्ते मुख्यवार्ताः पुनरेकवारम्। भारतीय वायुसेनायाः हेलीकॉप्टर यानम् MI-17V5 इति अद्य तमिलनाडोः नीलगिरी जनपदस्य कुन्नूरस्य अरण्ये दुर्घटनाग्रस्तं जातम्। अस्मिन् याने रक्षाप्रमुखः बिपिन रावतः तथा च 13 अन्ये आसन्। रक्षामन्त्री च प्रधानमन्त्रिणम् अस्याः दुर्घटनायाः विषये संसूचितवान्। श्वः संसदि सूचयिष्यति। वायुक्षेत्रे प्रक्षेपार्थं निर्मितस्य ब्रह्मोस प्रक्षेपास्त्रस्य संस्करणम् ओडिशायाः चान्दीपुरतः साफल्येन प्रक्षेपितं विस्फोटितं च। भारतीय रिजर्व बैंक इत्यनेन स्वकीयायां कुसीद प्रतिशततायां किमपि परिवर्तनं न कृतमस्ति। राष्ट्रपतिः रामनाथ कोविन्दः मुम्बय्यां जलसेनायाः 22 मिसाई वेसल स्क्वाड्रन इति सैनिकांशं राष्ट्रपतेः स्तरानुगुणकं सम्मानपताकां दत्तवान्। अपि च राष्ट्रव्यापि सूच्यौषध वितरण अभियानान्तर्गतं 45,00,000+29 कोटि उत्तर एकाब्ज संख्याकानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। सहैव स्वस्थतामितिश्च 98.36% संजाता अस्ति इति